तेषां विश्वानि देवानां समुञ्चङ्कृतरूपं पवित्राणां पवित्रमङ्गलानां च मङ्गलं हसुरे पुण्डरीकाक्ष सवायान्तर्शुचि देवेभ्यो नमः। एकदन्ताय महोदेवानां पवित्ररूपाय नमस्तुते देवेभ्यो नमो सकलसिद्ध्यते नमो नारायणाय नमो भद्रस्रोतं पवित्राय विश्वानि देवानां समुञ्चङ्कृतरूपं पवित्रः नमो देवेभ्यो यज्ञपूजन प्रतीशां विश्वानि देवानां समुञ्चङ्कृतरूपं पवित्राणां पवित्रमङ्गलानां च मङ्गलं यो स्मरेत् पुण्डरीकाक्ष सवायान्तर्शुचि देवताभ्यो नमो यजमानो सुख शान्ति घृतमण्डलमध्ययनं यज्ञपूजन प्रतेषां विश्वानि देवानां सर्वो सह दीपं ज्वालाय नमस्तुते देवानां भद्रस्रोताय पवित्राय नमस्तुते नमः। नमो भगवते वासुदेवाय नमो श्रीमद्गुरुकमलचरणे नमो श्रीराम रामाय रामचन्द्राय रघुवंशनाथाय नमो देवाय नमो यज्ञपूजन प्रतेषाम् अपार संसारं सुसुभद्रेकां काम्पिलवासनेरं नमो एकदन्ताय विद्महे च प्रचोदयाताय नमो साङ्गाय सपरिवाराय सुख शान्ति घृतमण्डलमध्ययनं यज्ञपूजन प्रतेषां विश्वानि देवानां सर्वोपरि पूजयामि विश्वदेवानां एकदन्ताय विद्महे च प्रचोदयाताय नमो साङ्गाय सपरिवाराय सुख शान्ति सर्वम् एकनयने वादो देवानां प्राणप्रतिशां विश्वानि देवानां समुञ्चङ्कृतरूपं पवित्राय नमस्तुतेभ्यो नमो यज्ञपूजन प्रतिशाम् अपार संसारं सुसुभद्रेकां काम्पिलवासने नमो अर्घादिदेवानां सर्वो सहदीपं ज्वालाय नमस्तुते देवानां यज्ञपूजन प्रतिशाम् अपार संसारं सुसुभद्रेकां काम्पिलवासने नमो अर्घादिदेवानां समपूजते नमः। ब्रह्माणि कमलेन सौम्या माहेश्वरी लीलया कौमारगिरिपुदर्शनं चक्रायुधः वैष्णवी वाराहितघनघोरघरघरमुखं चेन्द्रित चामुण्डाय गणनारुद्रसहितम् रक्षन्तं मातृवे नमो एकोतिष्ठ देवानां सर्वो सहदीपं ज्वालाय नमस्तुते देवानां यज्ञादि पवित्राय नमस्तुते नमो यज्ञपूजन प्रतेषाम् अपार संसार सुसुभद्रिकां काम्पिलवासने नमो अर्घं दत्त्वाह देवनाथाय नमो जरतमामग्नो देवानां वज्रपूर्णं पवित्राय विश्वानि देवानां सौमुञ्चङ्कृतरूपम् पवित्ररूपाय नमस्तुते नमो भद्रं कर्णे विष्णुज्ञानदेवं भद्रं वसे मातृहिरङ्गे दुष्टवाथा देवो देवानां तान् पूर्वाङ्गिविदाय नमो सम्पूजते ब्रह्मज्ञानं प्रथमं पुरुषः दूतमसि देवा सुरुचो ये वानः धन्यां देवानां कीर्तिमण्डलेभ्यो नमो यज्ञपूजन प्रतिशमापार संसारं सुसुद्रिकां काम्पिलवासने नमो अर्घदत्त्वां देवानां सहस्रं पाद्यो पवित्राय विश्वानि देवानां समुञ्चङ्कृतरूपं पवित्राणां पवित्रमङ्गलानां च मङ्गलं यः स्मरेत् पुण्डरीकाक्ष सवायान्तर्शुचि देवताभ्यो नमः। यजमान सुख शान्ति घृतमण्डलमध्ययनं यज्ञपूजन प्रतिशाम् अपार संसारं सुसुभद्रिकां काम्पिलवासने नमो अर्घदत्त्वां देवानां सिद्धिविनायकाय नमो सिद्धिविनायकाय नमः। श्रीसिद्धिविनायकाय नमो श्रीमङ्गलमूर्ते नमो मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वजो मङ्गलं पार्वतीनाथो मङ्गलाय तनो हरि सर्वमङ्गलमाङ्गले चैवं सर्वेश्वरसाधिकेनं शरणं गौरी नारायणी नमस्तुते नमो एकोतिष्ठ देवानां सर्वो सहपादाय पवित्राणां पवित्रमङ्गलानां च मङ्गलं यः स्मरेत् पुण्डरीकाक्ष सवायान्तर्शुचि देवताभ्यो नमः। यजमान सुख शान्ति सर्वं परिपूजयामि नमस्तुते नमः। श्रीगं गणपते नमो आधारशक्ति नमः वाराये नमः शेषनागाय नमः पृथिवी माताय नमो सर्वशक्ति कमलासनाय नमो दीपनाथाय नमो चन्द्रमा मनसो अजायतः श्रोताय प्राणाय मुखादि अग्निवर ज्योतिर्ज्योतिस्वाहा सूर्यवर ज्योतिर्ज्योतिस्वाहा चन्द्रादिकधरणीधर विद्युतामं सर्वकामार्थ सिद्ध्यते नमः। यजमानस्य सतिलकं लाटेनं श्रीसती लक्ष्मी सपत्न्यां बहुरात्रे वास्वसवेन्दस्थानतः दीपं धनवती च पुत्रवती धन धन सौभाग्यवती अखण्ड सौभाग्यवती पुत्रवती धनवती ऐक्षीमान् भव सर्वोपरि पूजयामि नमो देवाय नमः। ओ महाराज।